ॐ श्रीकृष्णाष्टकम्। श्रियाश्लिष्टो विष्णु स्थिरचरवपुरवेदविषयो धियां साक्षी शुद्धो हरिरसुरहन्ताब्जनयनः गदीशङ्खी चक्री विमलवनमाले स्थिररुचिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। यतः सर्वं जातं वियदनिलमुख्यं जगदिदं स्थितौ निःशेषं यो वति निजसुखांशेन मधुहा लये सर्वं स्वस्मिन् हरति कलयायस्तु स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। असूनायम्यादौ यमनियममुख्यैः सुकरणैर्निरुध्येदं चित्तं हृदि विलयमानीय सकलं यमीड्यं पश्यन्ति प्रवरमतयो मायिनमसौ शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। पृथिव्यां तिष्ठन्यो यमयति महीं वेदनधरा यमित्यादौ वेदो वदति जगतामीशममलं नियन्तारं ध्येयं मुनिसुरनृणां मोक्षदमसौ शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। महेन्द्रादिर्देवो जयति दितिजान्यस्य बलतो न कस्य स्वातन्त्र्यं क्वचिदपि कृतौ यत्कृतिमृते कवित्वादिर्गर्वं परिहरति योऽसौ विजयिनः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। विनायस्य ध्यानं व्रजति पशुतां सुकरमुखां विनायस्य ज्ञानं जनिमृतिभयं याति जनता विनायस्य स्मृत्या कृमिशतजनिं याति स विभुः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। नरातङ्कोत्तङ्कः शरणशरणो भ्रान्तिहरणो घनश्यामः वामो व्रजशिशुवयस्योऽर्जुनसखः स्वयंभूर्भूतानां जनक उचिताचारसुखदः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। यदा धर्मग्लानिर्भवति जगतां क्षोभकरणी तदा लोकस्वामी प्रकटितवपुः सेतुधृगजः सतां धाता स्वच्छो निगमगणगीतो व्रजपतिः शरण्यो लोकेशो मम भवतु कृष्णोऽक्षिविषयः। इति हरिरखिलात्माराधितः शङ्करेण श्रुतिविशदगुणोऽसौ मातृमोक्षार्थमाद्यः यतिवरनिकटे श्रीयुक्त आविर्बभूव स्वगुणवृत उदारः शङ्खचक्राब्जहस्तः। श्रीमच्छङ्कराचार्यकृतं कृष्णाष्टकं सम्पूर्णम्।